करुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापां निमातिभिरावृतां मयूखैरहमित्येव विभावजे भवानीं ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्राजिताक्षीं हेमाभां पीतवस्त्रां करकलितनसद्धेम पद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभजदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं ध्यायामि हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो भवावः आवाहयामि आप्यायस्वसमेतु ते विश्वतस्त्वमवृष्टिजं भवावाजस्य सङ्गथे सन्ते पजागंसि समुजन्धुवाध्यास्तं वृष्णिजान्यभिमातिशाहः आप्यायमानो अमृताय सोमधिविस्रवागुश्चुत्थमानि धिष्वा रथिक्रावण्णो अकारिशं कृष्णोरस्पस्य भाजिनः सुरभिनो मुखाकटप्रणआयुगं शितारिषतु शुक्रमसि ज्योतिरसि तेजोऽसि देवो वत्सभितोत्पुनातु अच्छद्रेण पवित्रेण वसोः सूर्यस्य रश्मिभिः मधुवाता अर्ताधिते मधुक्षरन्ति सिन्धवः माध्वीर्नस्तन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः स्वादुः पवस्वदिव्याय जन्मने स्वादुरिन्द्राय सुभवीतु नाम्ने स्वादुं मित्राय वरुणाय भाजभे बृहस्पतये मधुमाम् अदाभ्यः ताश्चर्करा अभवन् तच्छर्कराणागं शर्करत्वं वज्रो वै शर्कराः पशुरग्निर्यच्छर्कराभिरग्निं परिभिनोति वज्रेणैवास्मै पशून् परिगृह्णाति तस्मात् वज्रेण पशवः परिगृहीताः तस्मात् स्थेजानस्थेजसो नोपहरते त्रिसप्ताभिः पशुकामस्य परिभिनुजातु याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगं हसः तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्दे जङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं सृजन् देवीमुपह्वये श्रीर्मा देवी जुषताम् कांसो स्मितां हिरण्यप्राकारां हार्द्रान्दलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तां हिहोपह्वये श्रियं चन्द्रां प्रभासां यशसाद्वलन्तीं सृजन् लोके देवी दुष्टामुदारां तां पद्मिनीभीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तान् त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसा नुदन्तु माया अन्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुप्तिपाशामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् गन्धद्वारान् दुराधनुषां नित्यपुष्टाङ्गधीशिणीम् ईश्वरीं सर्वभूतानां ताभिहोपह्वये श्रियं श्रीर्मे भजतु लक्ष्मीर्मे नश्यतु मनसः काममाकूतं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य महिश्रीस्रजतां यशः कर्दमेन प्रजा भूता मजिसम्भव कर्तमा
श्रियं भासजभे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चित्रे तव समे गृहे च देवीं मातरं श्रियं भासजभे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो भवावः आर्द्रां यः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो भवावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वानु विन्देयं पुरुषानहम् यस्युजः प्रयतो भूत्वा जुहुयादाद्यमन्वहम् सृजः पञ्चदशर्कं च श्रीकामः सततं जपेत् आनन्दः कर्दमश्चैव चिक्लीतजिति विश्रुताः अर्षजस्ते त्रयः पुत्रा स्वयं श्रीदेवी देवता पद्मानने पद्मपूरु पद्माक्षि पद्मसम्भवे त्वं भजस्व पद्माक्षि भजस्व पद्माक्षि येन सौख्यन्दभाम्यहम् अश्वदाजि च गोधाजि धनदाजि महाधने धनं मे जुषतान् देवि सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्त्यश्वाजाभिगोरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं भाजुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेजसोमं पिबतो वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनि न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरिधिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि गौरी विमाय सलितान्हितक्षत्येकपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रियभतु सक्तो मे भाति पुना पुनन्तो यत्र धीरा मनसा वाचमक्रता अत्रा सखाय सख्यानि जानते भद्रैषां लक्ष्मीर्निहिताधिवाची जातवेदसे सुनवामसोमपराति यतो निदहाति वेदः स नः परुषदति दुर्गान् विश्वानामे भसिन्धुन्दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गान् देवीकं शरणमहं प्रपद्ये सुतरसे तरसे नमः अग्ने त्वं पारजानव्यो अस्मान् स्वस्तिभिरति दुर्गान् विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकाय तनयाय शून्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावादुरिताति परुषि दिने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यभिता तनूनां पृतनाजितकं सहमानमुग्रमग्निकं हुमेम
परमात्सतस्थातु तनः परुषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोषिकमीड्यो अध्वरेषु सनाच्च होतानं यश्च सत्सि स्वाञ्चाग्ने तनुवं विप्रजस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टभजुषो निषिक्तं तवेन्द्रविष्णोरनु सञ्चरेम नागस्य पृष्ठमभिसंवसाधो वैष्णवीं लोक इहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गेः प्रचोदयात् दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्थैः स्मृता मतिमतीव सुखान् ददासि दारिद्र्यदुःखभयहारिणि कात्पदन्या सर्वोपकारकरणाय सदार्द्रचित्ता ओम अंजलौ पूर्णपात्रभानजति हेत एवास्यां प्रजान् दधाति प्रजया हि मनुष्यः पूर्णः मुखं विमृष्टे अवभृतस्यैव रूपं कृत्वोत्तिष्ठति ओम योपां पुष्पं वेद स्वभान् प्रजावान् पशुमान् भवति चन्द्रभावा अपां पुष्पं स्वभान् प्रजावान् पशुमान् भवति ओम नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अंतरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये भासूर्यस्य रश्मिषु येषामप्सु सतः घृतं तेभ्यः सर्पेभ्यो नमः अर्घ्यास्म हव्यैर्नमसोऽभसद्या मित्रं देवं मित्रधेयन्नो अस्तु नो धातारो हविषा भर्धयन्तः शतं जीवेम शरदः सवीराः ॐ अग्निर्नः पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विचक्षणम् सविधा सञ्जुहोतना यस्य भान्तिरश्वयो यस्य केतवः यस्येमा विश्वाभुवनानि सर्वा सकृत्तिकाभिरभिसंवसानः अग्निर्नो देवः स्वभिते दधातु सम्राजं च भिदाजं चाभिस्त्रैर्याचनो गृहे लक्ष्मीर्राष्ट्रस्य जामुखे तजा भासकं सृजामसि सन्ततश्रीरस्तु समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु श्रीकनकमहालक्ष्मीदेव्यै नमः कर्पूरभेदाजनं दर्शयामि श्रीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि नमः पार्वतीपतये हर हर महादेव गोविन्द गोविन्द ॐ पद्मप्रिये पद्मने पद्महस्ते पद्मालये पद्मललाजताक्षै पुष्पप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व
सा पद्मासनस्था विपुलकटितटे पद्मपत्राजताक्षयगम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिघनखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूततमस्तदेववनितान् लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा पराङ्कुशौ पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् सुवर्णमन्त्रपुष्पं समर्पयामि देवसुवामेतानि हवीगुंसि भवन्ति एतावन्तो वै देवानागं सवाः त एवास्मै सवान् प्रयच्छन्ति त एनं पुनः सुमन्ते राज्याय देवसो राजा भवति देवदेव्याः अनन्तभोगो अस्तु चामरेण बीजदामि सर्वोपचारान् समर्पयामि अपराधसहस्राणि कृजन्ते हर्निशं मया दासोऽयं वितमां मत्वा क्षमस्व परमेश्वरी क्षमस्व परमेश्वरी क्षमस्व परमेश्वरी अपराधनमस्कारान् समर्पयामि सर्वोपचारान् समर्पयामि सर्वे जनाः सुखिनो भवन्तु।